प्रश्नोपनिषत्। प्रथमः प्रश्नः। अथ कबन्दी कात्यायन उपेत्य पप्रच्छ, भगवन् कुतो वा इमाः प्रजाः प्रजायन्त इति। तस्मै स होवाच, प्रजाकामो वै प्रजापतिः स तपोतप्यत स तपस्तप्त्वा समिधुनमुत्पादयते रयिं च प्राणं चेत्येतौ मे बहुधा प्रजाः करिष्यत इति। आदित्यो ह वै प्राणो रयिरेव चन्द्रमा रयिर्वा एतत् सर्वं यन्मूर्तं च मूर्तं च तस्मान्मूर्तिरेव रयिः। अतादित्य उदयन् यत् प्राचीं दिशं प्रविशति तेन प्राच्यान् प्राणान् रश्मिषु सन्निधत्ते। यद्दक्षिणां यत्प्रतीचीं यदुदीचीं यद्ददो यद्धूर्ध्वं यदन्तरादिशो यत्सर्वं प्रकाशयति तेन सर्वान् प्राणान् रश्मिषु सन्निधत्ते। स एष वैश्वानरो विश्वरूपः प्राणो अग्निरुदयते तदेतदृचा अभ्युक्तम्। विश्वरूपं हरिणं ध्यातवेदसं पारायणं ज्योतिरेकं तपन्तं सहस्ररश्मिः शतदा वर्तमानः प्राणप्रजानामुदयत्येष सूर्यः। द्वितीय प्रश्नः। अथ हैनं भार्गवो वैदर्भी पप्रच्छ, भगवन् कत्येव देवाः प्रजां विदारयन्ते कतर एतत् प्रकाशयन्ते कः पुनरेषां वरिष्ठः इति। तस्मै स होवाच, आकाशो हवा एष देवो वायुरग्निराप पृथिवी वाङ्मनश्चक्षुश्रोत्रं च ते प्रकाशाभिवदन्ति। वयमेतद्बाणमवष्टभ्य विदारयामः। तान् वरिष्ठप्राण उवाच, मामोहमापद्यत अहमेवैतत् पञ्चदात्मानम् प्रविभज्यैतद्बाणमवष्टभ्य विदारयामीति। हे अश्रद्धदाना बभूव सो अभिमानादूर्ध्वमुत्क्रामत इव तस्मिन्नुत्क्रामद्यतेतरे सर्व एवोत्क्रामन्ते तस्मिंश्च प्रतिष्ठमाने सर्व एव प्रातिष्ठन्ते। तद्यथामक्षिका मधुकरराजानम् उत्क्रामन्तं सर्वा एवोत्क्रामन्ते तस्मिंश्च प्रतिष्ठमाने सर्वा एव प्रातिष्ठन्त। एवं वाङ्मनश्चक्षुः श्रोत्रं च ते प्रीताः प्राणं स्तुवन्ति। एषो अग्निस्तपत्येष सूर्य एष पर्जन्यो मघवानेष वायुः एष पृथ्वीरयिर्देव सदसच्चामृतं च यत्। अरा इव रतनाभौ प्राणे सर्वं प्रतिष्ठितं ऋचो यजुंषि सामानि यज्ञक्षत्रं ब्रह्म च। प्रजापतिश्चरसि गर्भे त्वमेव प्रतिजायसे तुभ्यं प्राणप्रजास्त्विमा बलिं हरन्ति यः प्राणैः प्रतितिष्ठसि। तृतीय प्रश्नः। अथ हैनं कौशल्यश्चाश्वलायन पप्रच्छ, भगवन् कुत एष प्राणो जायते कथमायति अस्मिन् शरीर आत्मानं वा प्रविभज्य कथं प्रातिष्ठते केनोत्क्रमते कथं बाह्यमभिदत्ते कथमध्यात्ममिति।
तस्मै स होवाच आत्मन एष प्राणो जायते यतेषा पुरुषे चायैतस्मिन्नेतदा ततं मनोकृतेनायात्यस्मिन् शरीरे वायुपस्ते अपानं चक्षुश्रोत्रे मुखनासिकाभ्यां प्राणः स्वयं प्रातिष्ठते मध्ये तु समानः एष ह्येतद्धुतमन्नं समं नयति तस्मादेताः सप्तार्चिषो भवन्ति उत्पत्तिमायतिं स्थानं विभुत्वं चैव पञ्चदा अध्यात्मं चैव प्राणस्य विज्ञायामृतमश्नुते विज्ञायामृतमश्नुत इति। चतुर्थप्रश्नः अत हैनं सौर्यायणी गार्ग्यः पप्रच्छ भगवन् एतस्मिन् पुरुषे कानि स्वपन्ति कान्यास्मिन् जाग्रति कतर एष देवः स्वप्नान् पश्यति कस्यैतत् सुखं भवति कस्मिन्नु सर्वे सम्प्रतिष्ठिता भवन्तीति। तस्मै स होवाच यथा गार्ग्यमरीचयो अर्कस्यास्तं गच्छतः सर्वा एतस्मिन् तेजो मण्डल एकीभवन्ति ताः पुनः पुनरुदयत प्रचरन्त्येवं हवैतत् सर्वं परे देवे मनस् एकीभवति तेन तर्ह्येष पुरुषो न शृणोति न पश्यति न जिघ्रति न रसयते न स्पृशते नाभिवदते न दत्ते नानन्दयते न विसृजते यायते स्वपिति इत्याचक्षते स यथा सौम्य वयांसि वासो वृक्षं सम्प्रतिष्ठन्ते एवं हवै तत्सर्वं पर आत्मनि सम्प्रतिष्ठते पृथिवी च पृथिवीमात्रा च आपश्च आपोमात्रा च तेजश्च तेजोमात्रा च वायुश्च वायुमात्रा च आकाशश्च आकाशमात्रा च चक्षुश्च द्रष्टव्यं च श्रोत्रं च श्रोत्रव्यं च घ्राणं च घ्रातव्यं च रसश्च रसयितव्यं च त्वक् च स्पर्शयितव्यं च वाक् च वक्तव्यं च हस्तौ च आदातव्यं च उपस्थश्च आनन्दयितव्यं च वायुश्च विसर्जयितव्यं च पादौ च गन्तव्यं च मनश्च मन्तव्यं च बुद्धिश्च बोधव्यं च अहङ्कारश्च अहं कर्तव्यं च चित्तं च चेतयितव्यं च तेजश्च विद्योतयितव्यं च प्राणश्च विदारयितव्यं च विज्ञानात्मा सह देवैश्च सर्वैः प्राणाभूतानि सम्प्रतिष्ठन्ति यत्र तदक्षरं वेदयते यस्तु सौम्य स सर्वज्ञः सर्वमेवाविवेशेति। पञ्चमप्रश्नः अत हैनं शैभ्य सत्यकाम पप्रच्छ स यो ह वै तद्भगवन् मनुष्येषु प्रायणान्तम् ओङ्कारम् अभिध्यायीत कथमं वाव स तेन लोकं जयतीति। तस्मै स होवाच एतद्वै सत्यकाम परं चापरं च ब्रह्म यदोङ्कारः तस्माद्विद्वान् एतेनैवायतनेन एकतरम् अन्वेति ऋग्भिरेतं यजुर्भिरन्तरिक्षं सामभिर्यत्तत्कवयो वेदयन्ते तमोङ्कारेणैवायतनेन अन्वेति विद्वान् यत्तच्छान्तम् अजरम् अमृतम् अभयं परं चेति।